स्फटिकाकृतिदेवेशं वाजीशं ज्ञानसागरवं शारदायै प्रदातारं विद्यां वन्दे हयाननवम् आदौ प्रणवनादं च सर्वमन्त्रस्वरूपकम् ब्रह्मविद्यारहस्यं तत् सरस्वत्यै ददौ विभुः ऋग्यजुस्सामहर्वाणि तथैवाथर्वणानि च श्रुतिरूप समस्तानि वाणि चित्ते न्यवेशयतुम् शब्दब्रह्ममयं शास्त्रं व्याकरणं महत्तरं पदवाक्यप्रमाणानि पद्मजायै प्रदर्शयतु गायत्री प्रमुखान् छन्दान् मन्त्रशक्ति प्रबोधकान् अक्षराणां विलासांश्च वीणपाण्यै प्रदत्तवान् सप्तस्वरमयं नादं रागतालसमन्वितम् गान्धर्ववेद सर्वस्वं वाग्देव्यै स समर्पयतम् तर्कवेदान्तमीमांसा धर्मशास्त्रार्थनिर्णयम् सकलं दर्शनं देववब्राह्मीं प्रत्युपदिष्टवरान् काव्यनाटकतत्त्वानि नवरसा समन्वितान् अलङ्काररहस्यानि वाण्यै देवो हयाननः पुराणेतिहासानि स्मृतिशास्त्राणि यानि च ज्ञानदृष्टिस्वरूपेण दिव्यवाण्यै प्रदत्तवान् चतुष्षष्टिकलारूपां सृष्टिस्थितिलयात्मिकां सर्वविद्यामयीं शक्तिं शारदायै हयाननः वेदां प्रज्ञां विवेचं च धारणाशक्तिमुत्तमाम् अज्ञानध्वान्तसूर्याभां ददौ वागीश्वरः परहयन् एवं श्रीहयग्रीवाद्यां विद्यां प्राप सरस्वती तया त्रिभुवनं सर्वं ज्ञानालोकेन भासते इदं हयमुखेनोक्तं ज्ञानप्रदमनुत्तमं सीतारामानुजकृतं स्तोत्रं सर्वार्थसाधकम् इदं हयमुखेनोक्तं ज्ञानप्रदमनुत्तमं सीतारामानुजकृतं स्तोत्रं सर्वार्थसाधकम्